श्री वाराही कवचस्तोत्र अस्य श्री वाराही कवचस्य त्रिलोचन ऋषिः अनुष्टप्छन्दः श्री वाराही देवता ॐ बीजम् गौं शक्तिः स्वाहेति कीलकम् సర్వ శత్రు మమత్రునాశనా జపే చంద్ర వినియోగ్యా్రనీలవర్ణా చంద్రోచిష్ణుహరేంద్రామాతృభైరవ సేవి జ్వలన్మణిగ ప్రోక్తామావిలంబిత स्त्रशस्त्राणि सर्वाणि तत् कार्योचितानि च एतैः समस्तैर्विधं बिभ्रतीं मुसलं हलं पात्वा हिंस्रान्हिकवचं भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्धिं रक्षार्थं घोरशत्रुनिवृत्तिदम् वार्ताली मे शिरः पातु घोरा नेत्रे वराह वराहवदना पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्धिनी पातु मे पातु पातु मोहिनीजिह्वां स्तम्भिनी कन्थमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढाकरौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मे ड्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जघनं स्तम्भिनी तथा चण्डोश्चण्डश्चोरुयुगं जानुनी शत्रुमर्दिनि जङ्घाद्वयं भद्रकाली महाकाळी च गुल्भयो पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षिणी तथा युक्ता, युक्ता स्थितं नित्यं सर्वपापापाप्रमुच्यते सर्वे समर्थ्यसंयुक्तं भक्तरक्षणतत्परम् समस्तदेवता सर्वं सव्यं विष्णोः पुनार्दने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्व वाराही कवचं नित्यं त्रिसन्ध्यं यः पटेन्नरः तथाविधम्भूतगणाना स्पृशन्ति कदाचन ग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षा रक्षाति सर्वदा इति वाराही कवचम् सम्पूर्णम्